अस्य गृहस्य सर्वमङ्गलप्राप्त अवाप्यात् सिद्ध्यर्थं, गृहस्य सर्वमङ्गलप्राप्त अवाप्यात् सिद्ध्यर्थं, रुक्मणी सत्यभामा गोदासमेत नवनीतकृष्णस्वामिनः पादारविन्दयो कमलारविन्दयो पुष्पार्शं श्रीकृष्णाय नमः। ओं देवहीनन्दनाय नमः। ओं कंसमङ्गलाय नमः। ओं हरे नमः। ओं सुजये नमः। ओं स्वाहाय नमः। ओं सुधाय नमः। ओं धन्याय नमः। ओं हिरण्मयी नमः। ओं नित्यपुष्टाय नमः। ओं भार्यै नमः। चित्ताय नमः। ओं लोकशोकविनाशिने नमः। ओं धर्मनिलयाय नमः। वैकुण्ठाय नमः। पुरुषाय नमः। ओं विठ्ठलाय नमः। ओं क्षेत्रज्ञाय नमः। ओं अक्षराय नमः। ओं योगाय नमः। योगदानराय नमः। प्रधानपुरुषेश्वराय नमः। ओं नारसिंहपुरुषे नमः। श्रीमते नमः। ओं रुक्मिणी सत्यभामा नमो पादारविन्दयुगलाष्टोत्तर शतदिव्यनामार्चनं सम्पूर्णं। சேவிச்சுக்கோங்க. கொண்டல் வண்ணனை கோலனாய் வெண்ணெய் உண்டவாய் நின்னுள்ளம் கவர்ந்தானே அண்டர்கோன் அரங்கன் அமுதனை கண்டகன்கள் மற்றொன்றனை காணாது சர்வம் நவநீதமயம் நவநீத கிருஷ்ணன் கடாட்சம் என்றும்.